ओम नमः पार्वती पते हर हर महादेव। बोले शंकर भगवान की जय। हरि ओम गणनाथ सरस्वती रवि शुक्र बृहस्पति पंचेतान् संस्मरे नित्यं। पंचेतान् संस्मरे नित्यं वेदवाणी प्रवर्तये। मन में जो है ओम नमः शिवाय की धारा चलती रहे। ये लो दूध डालते रहे। बोले शंकर भगवान की जय। हरि ओम गणानान्त्वा गणपति गंगावामहे प्रियानान्त्वा प्रियपति गंगावामहे निधीनान्त्वा निधिपति गंगावामहे वासो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा गायत्री तिष्ठुब्जागत्यानुष्टो पङ्क्त्या सह बृहत्स्नेहाककुक्षोचेभिः साम्यां तुत्वाधिपदा च दुःपदा द्विपदा च गणपदाः विछन्दा च छन्दाः रोचेभिः साम्यां तुत्वा सहस्रोमाः छन्दस आयताः सहस्रमालयाः सप्तदेव्याः पूर्वेषां बन्धमनुदिश्य धीरा अन्वाले वीरेरथ्यो न समेन्न यज्जाग्रतो दूरमुदै दैवं तदो सप्तस्यादैवैनि दूरं गमं ज्योतिकान् ज्योतिरेकान् तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यवसो मनीकिनो जग्ने गणवन्ते विदधे बुधिराः जडपूर्वं यक्षवन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु तत्प्रज्ञानमुदजेनो हृदिश्च जनियोतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविगत्परिग्रहि ताममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजयोगुंके यस्मिन् प्रतिष्ठिता रहना भाविवाराः यस्मिश्चित्तगुं सर्वभूतं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु सुधारधीरत्वा निवजन्मानुज्ञाने नीयते वेयो विर्वाजिनक्तिवा हित्वादिष्टं जदधिरं जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ सहस्रशीर्षा गुरुखः सहस्राक्षः सहस्रपादः स भूमिं सर्वतस्पृत्वा यतिष्ठदशाङ्गुलं पुरुखाये वेदगुं सर्वं यद्भूतं यच्च भाव्यं भूतामृतत्वस्य सानो जदन्नेन तिरोहति एतावानस्य महिमानो जायाश्च पुरुखः पादो शक्तितवा भूतानि त्रिपादस्य ऋतं दिवि त्रिपादोर्ध्व उदयितपुरुखः पादो सेहाभवत् पुनः ततो विक्वं विक्रामत्शासनासने अभि ततो विराड जायत विराजो नलिपुरुखः स जातो अद्यानित्यतपश्चाद् भूमिमथो पुरः तस्मादग्ना सर्वभूतः सम्प्रीतं बृहदाज्यं पशुस्ताश्चक्रे वायव्यानारण्याग्राम्याश्च ये तस्मादग्ना सर्वभूतानि च सामानि जग्निरे छन्दागुंसि जग्निरे तस्माद्यदुस्तसमादजायत तस्मादस्वा अजायन्त जेकेजो भयादतः गावो जग्निरे तस्माजात अजावयः तं जग्नं वर इति प्रोक्षन् पुरुखं जातमग्रतः ते अन्नमुखं किमस्या चेत् किं बाहु